अथ श्रीमूकपञ्चशती स्तुतिशतकं श्लोकास् 26-30। कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनीसन्तानानाम् अरुन्तुदशेखराः नयनसरणेर्नेदीयां सह कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोस्तपः फलविभ्रमाः अचरममिषुं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने चङ्क्रम्ये अहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैः दुष्टैर्धनैरुदरम्भरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनःपेटी रत्नं स्फुरत्करुणानटी विहरणकलागेहं काञ्चीपुरी मणिभूषणम् जगति महतो मोहव्याधेर्नृणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भताम् मुनिजनमनोधाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितटप्राग्भाराय अक्षराय परमात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन त्रितयसरसक्रीडा सौधाङ्गणाय नमो नमः।